शन्नो भवत्वनियमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम् ॐ शान्ति शान्ति शान्तिः। हरिः ॐ यश्चन्दसां वृषभो विश्वरूपः छन्दोभ्योऽध्यमृतात् सम्बभूव तमेन्द्रो मेधया स्पृणोतु अमृतस्य देवधारणो भूयासम् शरीरं मे विचर्षणम् जिह्वा मे मधुमत्तमा कर्णाभ्यां भूरिविश्रुवम् ब्रह्मणः कोशोऽसि मेधया पिहितः श्रुतं मे गोपाय हरिः ॐ श्रीगुरुभ्यो नमः हरिः ॐ। सति आचार्यस्य गमने कदाचिन्मुक्तिदायकं काशीक्षेत्रं प्रति सह गौर्या मार्गेषु शङ्करम् अन्त्यवेशधरं दृष्ट्वा गच्छ गच्छ इति अब्रवीत्। शङ्करः सोऽपि चाण्डालः तं पुनः प्राह शङ्करम् अन्नमयात् अन्नमयम् अथवा चैतन्यमेव चैतन्यात् हे द्विजवर दूरीकर्तुं वाञ्छसि किं ब्रूहि गच्छ गच्छेति। किं गङ्गाम्बुनिबिम्बितेऽम्बरमणौ चाण्डालवाटीपयः पूरे चान्तरमस्ति काञ्चन घटे मृत्कुम्भयोर्वाम्बरे प्रत्यग्वस्तुनि निस्तरङ्गसहजानन्दावबोधाम्बुदौ विप्रोऽयं श्वपचोऽयमित्यपि महान् कोऽयं विभेदभ्रमः। शङ्कर उवाच जाग्रत्स्वप्नसुषुप्तिषु स्फुटतरा या संविदुजृम्भते या ब्रह्मादिपिपीलिकान्ततनुषु प्रोता जगत्साक्षिणी सैवाहं न च दृश्यवस्त्विति दृढप्रज्ञास्ति यस्यापि चेत्
सतु द्विजोऽस्तु गुरुरित्येषा मनीषा मम ब्रह्मैहाहमिदं जगच्च सकलं चिन्मात्रविस्तारितम् ब्रह्मैवाहमिदं जगच्च सकलं चिन्मात्रविस्तारितम् सर्वं चैतदविद्यया त्रिगुणया शेषं मया कल्पितम् इत्थं यस्य दृढामतिः सुखतरे नित्ये परे निर्मले चाण्डालोऽस्तु सतु द्विजोऽस्तु गुरुरित्येषा मनीषा मम शश्वन्नश्वरमेव विश्वमखिलम् निश्चित्य वाचा गुरोः विदिताखिलशास्त्रसुधा जलधे महितोपनिषत्कथितार्थनिधे हृदये कलये विमलं चरणं भवशङ्करदेशिकमे शरणम् भवशङ्करदेशिकमे शरणम् करुणावरुणालय पालय माम् भवसागरदुःखविदूनहृदम् रचयाखिलदर्शनतत्त्वविदम् भवशङ्करदेशिकमे शरणम् भवशङ्करदेशिकमे शरणम् भवता जनता सुखिता भविता निजबोधविचारणचारुमते कलयेश्वर जीवविवेकविदं भवशङ्करदेशिकमे शरणम् भवशङ्करदेशिकमे शरणम् भव एव भवानिति मे नितराम् समजायत चेतसि कौतुकिता मम वारय मोहमहाजलधिं भवशङ्करदेशिकमे शरणम् भवशङ्करदेशिकमे शरणम् सुकृतेऽधिकृते बहुधा भवतो भविता समदर्शनलालसता अतिदीनमिमं परिपालय मां भवशङ्करदेशिकमे शरणम् भवशङ्करदेशिकमे शरणम् जगतीमवितुं कलिता कृतयो विचरन्ति महामहसच्चलतः
अहिमांशुरिवात्र विभाति गुरो भव शङ्कर देशिक मे शरणम् भव शङ्कर देशिक मे शरणम् गुरुपुङ्गव पुङ्गवकेतनते समतामयतां नहि कोऽपि सुधीः शरणागतवत्सल तत्त्वनिधे भव शङ्कर देशिक मे शरणम् भव शङ्कर देशिक मे शरणम् विदितानमय विशदैककला न च किञ्चन काञ्चनमस्ति गुरो द्रुतमेव विधेहि कृपां सहजां भव शङ्कर देशिक मे शरणम् भव शङ्कर देशिक मे शरणम् प्रति आचार्यस्य गमने कदाचिन्मुक्तिदायकं काशीक्षेत्रं प्रति सह गौर्या मार्गेषु शङ्करम् अन्त्यवेशधरं दृष्ट्वा गच्छ गच्छ इति अब्रवीत्। शङ्करः सोऽपि चाण्डालः तं पुनः प्राह शङ्करम् अन्नमयाद् अन्नमयम् अथवा चैतन्यमेव चैतन्यात् हे द्विजवर दूरीकर्तुं वाञ्छसि किं ब्रूहि गच्छ गच्छेति। किं गङ्गाम्बुनिबिम्बितेऽम्बरमणौ चाण्डालवाटीपयः पूरे चान्तरमस्ति काञ्चन घटे मृत्कुम्भयोर्वाम्बरे प्रत्यग्वस्तुनि निस्तरङ्गसहजानन्दावबोधाम्बुदौ विप्रोऽयं श्वपचोऽयमित्यपि महान् कोऽयं विभेदभ्रमः। शङ्कर उवाच जाग्रत्स्वप्नसुषुप्तिषु स्फुटतरा या संविदुजृम्भते या ब्रह्मादिपिपीलिकान्ततनुषु प्रोता जगत्साक्षिणी सैवाहं न च दृश्यवस्त्विति दृढप्रज्ञास्ति यस्यापि चेत् चाण्डालोऽस्तु स तु द्विजोऽस्तु गुरुरित्येषा मनीषा मम। ब्रह्मैहाहमिदं जगच्च सकलं चिन्मात्रविस्तारितम् ब्रह्मैवाहमिदं जगच्च सकलं चिन्मात्रविस्तारितम् सर्वं चैतदविद्यया त्रिगुणया शेषं मया कल्पितम् इत्थं यस्य दृढामतिः सुखतरे नित्ये परे निर्मले चाण्डालोऽस्तु स तु द्विजोऽस्तु गुरुरित्येषा मनीषा मम।
शश्वन्नश्वरमेव विश्वमखिलम् निश्चित्य वाचा गुरोः नित्यम् ब्रह्म निरन्तरम् विमृशता निर्व्याजशान्तात्मना भूतम् भावि च दुष्कृतम् प्रदहता संविन्मये पावके प्रारब्धाय समर्पितम् स्ववपुः इत्येषा मनीषा मम यातीयम् नरदेवतादिभिः अहमित्यन्तःस्फुटा गृह्यते यद्भासा हृदयाक्षदेहविषयाः भान्ति स्वतो चेतनाः ताम् भास्यै तर्कमण्डलनिभाम् स्फूर्तिम् सदा भावयन् योगी निर्वृतमानसो हि गुरुः इत्येषा मनीषा मम यत्सौख्याम्बुधिलेशलेशत इमे शक्रादायो निर्वृता यच्चित्ते नितराम् प्रशान्तकलने लब्धा मुनिर्निर्वृतः यस्मिन् नित्यसुखाम्बुधौ गलितधीः ब्रह्मैव न ब्रह्मवित् यः कश्चित् स सुरेन्द्रवन्दितपदो नूनम् मनीषा मम अजम् निर्विकल्पम् निराकारमेकम् निरानन्दमानन्दमद्वैतपूर्णम् परम् निर्गुणम् निर्विशेषम् निरीहम् परब्रह्मरूपम् गणेशम् भजेम परब्रह्मरूपम् गणेशम् भजेम गुणातीतमानम् चिदानन्दरूपम् चिदाभासकम् सर्वगम् ज्ञानगम्यम् मुनिध्येयमाकाशरूपम् परेशम् परब्रह्मरूपम् गणेशम् भजेम परब्रह्मरूपम् गणेशम् भजेम जगत्कारणम् कारणज्ञानरूपम् सुरादिम् सुखादिम् गुणेशम् गणेशम् जगद्व्यापिनम् विश्ववन्द्यम् सुरेशम् परब्रह्मरूपम् गणेशम् भजेम परब्रह्मरूपम् गणेशम् भजेम
उद्यद्भानुसहस्रकोटिसदृशा केयूरहारोज्ज्वला बिम्बोष्टीं स्मितदन्तपङ्क्तिरुचिरा पीताम्बरालङ्कृता विष्णुब्रह्मसुरेन्द्रसेवितपदा तत्त्वस्वरूपां शिवा मीनाक्षीं प्रणतोऽस्मि सन्ततमहम् कारुण्यवारां निधिम् मुक्ताहारलसत्किरीटरुचिरा पूर्णेन्दुवक्त्रप्रभा शिञ्जन्नूपुरकिङ्किणीमणिधरा पद्मप्रभाभासुरा सर्वाभीष्टफलप्रदां गिरिसुता वाणीरमासेविता मीनाक्षीं प्रणतोऽस्मि सन्ततमहम् कारुण्यवारां निधिम् श्रीविद्यां शिववामभागनिलया ह्रीङ्कारमन्त्रोज्ज्वला श्रीचक्राङ्कितबिन्दुमध्यवसतिम् श्रीमत्सभानायिका श्रीमत्षण्मुखविघ्नराजजननी श्रीमज्जगन्मोहिनी मीनाक्षीं प्रणतोऽस्मि सन्ततमहम् कारुण्यवारां निधिम् श्रीमत्सुन्दरनायिकां भयहरां ज्ञानप्रदां निर्मला श्यामाभां कमलासनार्चितपदा नारायणस्यानुजा वीणा वेणुमृदङ्गवाद्यरसिका नानाविधामम्बिका मीनाक्षीं प्रणतोऽस्मि सन्ततमहम् कारुण्यवारां निधिम् नानायोगिमुनीन्द्रहृत्सु वसतिम् नानार्थसिद्धिप्रदा नानापुष्पविराजिताङ्घ्रियुगला नारायणेनार्चिता नादब्रह्ममयीं परात्परतरा नानार्थतत्त्वात्मिका मीनाक्षीं प्रणतोऽस्मि सन्ततमहम् कारुण्यवारां निधिम् प्रातस्मरामि हृदि संस्फुरदात्मतत्त्वम् सच्चित्सुखं परमहंसगतिं तुरीयम् यत्स्वप्नजागरसुषुप्तमवैति नित्यम् तद्ब्रह्मनिष्कलमहं न च भूतसङ्घः प्रातर्भजामि मनसा वचसामगम्यम्
वाचो विभान्ति निखिला यदनुग्रहेण यन्नेति नेति वचनैः निगमा अवोचुः तं देवदेवमजमच्युतमाहुरग्र्ययम् प्रातर्नमामि तमसः परमर्कवर्णम् पूर्णं सनातनपदं पुरुषोत्तमाख्यम् यस्मिन्निदं जगदशेषमशेषमूर्तौ रज्ज्वां भुजङ्गम इव प्रतिभासितं वै ततो युद्धः परिश्रान्तम् समरे चिन्तया स्थितम् रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितम् दैवतैश्च समागम्य द्रष्टुमभ्यागतो रणम् उपगम्याब्रवीद्रामम् अगस्त्यो भगवान् ऋषिः राम राम महाबाहो शृणु गुह्यं सनातनम् येन सर्वानरीन् वत्स समरे विजयिष्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनम् जयावहं जपेन्नित्यम् अक्षय्यं परमं शिवम् सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनम् चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमम् रश्मिमन्तं समुद्यन्तम् देवासुरनमस्कृतम् पूजयस्व विवस्वन्तम् भास्करं भुवनेश्वरम् सर्वदेवात्मको ह्येषः तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवस्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यपां पतिः पितरो वसवः साध्याः
ह्यश्विनौ मरुतो मनुः वायुर्वह्निः प्रजाप्राणः ऋतुकर्ता प्रभाकरः आदित्यसविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुः स्वर्णरेतादिवाकरः हरिदश्वः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भुः त्वष्टामार्ताण्ड अंशुमान् हिरण्यगर्भः शिशिरः तपनो भास्करो रविः अग्निगर्भोदिते पुत्रः शङ्खः शिशिरनाशनः व्योमनाथस्तमो भेदी ऋग्यजुस्सामपारगः घनवृष्टिरपां मित्रो विन्ध्यवीथीप्लवङ्गमः आतपीमण्डलीं मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेज रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जयभद्राय हर्यश्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नम उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यायादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः तप्तचामीकराभाय वह्नये विश्वकर्मणे नमस्तमोभिनिघ्नाय रवये लोकसाक्षिणे नाशयत्येष वैभूतम् तदेव सृजति प्रभुः पायत्येष तपत्येष वर्ष्यत्येष गभस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष एवाग्निहोत्रम् च फलम् चैवाग्निहोत्रिणाम् वेदाश्च क्रतवश्चैव क्रतूनाम् फलमेव च यानि कृत्यानि लोकेषु
सर्व एष रविः प्रभुः येनमापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चित् नावसीदति राघव पूजयस्वैनमेकाग्रो देवदेवम् जगत्पतिम् एतत्त्रिगुणितम् जप्त्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणम् त्वम् वधिष्यसि एवमुक्त्वा तथागस्त्यो जगाम च यथागतम् एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा धारयामास सुप्रीतो राघवः प्रयतात्मवान् आदित्यम् प्रेक्ष्वदप्त्वा तु परम् हर्षमवाप्तवान् त्रिराचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान् रावणम् प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमत् सर्वयत्नेन महता वधे तस्य धृतोऽभवत् अतरविरवदन्निरीक्ष्य रामम् मुदितमनाः परमम् प्रहृष्यमाणः निशिचरपतिसंक्षयम् विदित्वा सुरगणमध्यकतो वचस्त्वरेति हरिः ॐ श्रीललिता महात्रिपुरसुन्दर्यै नमः। अस्य श्रीललिता सहस्रनामस्तोत्रमहामन्त्रस्य वशिन्यादिवाग्देवता ऋषयः अनुष्टुप्छन्दः श्रीललिता परमेश्वरी देवता श्रीमद्वाग्भवकूटेति बीजम् मध्यकूटेति शक्तिः शक्तिकूटेति कीलकम् मूलप्रकृतिरिति ध्यानम् श्रीललिता महात्रिपुरसुन्दरी प्रसादसिद्धिद्वारा चिन्तितफलव्याप्त्यर्थे श्रीललिता सहस्रनामपारायण जपे विनियोगः। ध्यानम् सिन्धूरारुणविग्रहान् त्रिनयनाम् माणिक्यमौलिस्फुरत् तारानायकशेखराम् स्मितमुखीमापीनवक्षोरुहाम् पाणिभ्यामलिपूर्णरत्नचषकम् रक्तोत्पलम् बिभ्रती सौम्याम् रत्नघटस्थरक्तचरणाम् ध्यायेत् परामम्बिकाम् ध्यायेत् पद्मासनस्थाम् विकसितवदनाम् पद्मपत्रायताक्षी हेमाभाम् पीतचैलाम् करकलितसलद्धेम पद्माम् वराङ्गी सर्वालङ्कारयुक्ताम् सततमभयदाम् भक्तनम्राम् भवानी
श्रीविद्याम् शान्तमूर्तिम् सकलसुरनुताम् सर्वसम्पत्प्रदात्री श्रीमाता श्रीमहाराज्ञी श्रीमत्सिंहासनेश्वरी चिदग्निकुण्डसम्भूता देवकार्यसमुद्यता उद्यद्भानुसहस्राभा चतुर्बाहुसमन्विता रागस्वरूपपाषाढ्या क्रोधाकाराङ्कुशोज्ज्वला मनोरूपेक्षुकोदण्डा पञ्चतन्मात्रसायका निजारुणप्रभापूरमज्जद्ब्रह्माण्डमण्डला चम्पकाशोकपुन्नागसौगन्धिकलसत्कच कुरुविन्दमणिश्रेणीकनत्कोटीरमण्डिता अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता मुखचन्द्रकलङ्काभमृगनाभिविशेषका वदनस्मरमाङ्गल्यगृहतोरणचिल्लिका वक्त्रलक्ष्मीपरीवाह चलन्मेनाभलोचना नवचम्पकपुष्पाभनासादण्डविराजिता ताराकान्तितिरस्कारिनासाभरणभासुरा कदम्बमञ्जरी क्लुप्तकर्णपूरमनोहर ताटङ्कयुगळीभूततपनोडुममण्डल पद्मरागशिलादर्शपरिभाविकपोलभूः नवविद्रुमबिम्बश्रीन्यक्कारिरदनच्छदा शुद्धविद्याङ्कुराकारद्विजपङ्क्तिद्वयोज्ज्वला कर्पूरवीटिकामोदस्तमाकर्ष्यद्दिगन्तरा निजसल्लापमाधुर्या विनिर्भत्सितकच्छपि मन्दस्मितप्रभापूरमज्जत्कामेशमानस अनाकलितसादृश्यच्युबुकश्रीविराजिता कामेशबद्धमाङ्गल्यसूत्रशोभितकन्धरा कनकाङ्गदकेयोरकमनीयभुजान्विता रत्नग्रैवेयचुन्ताकालोलमुक्ताफलान्विता कामेश्वरप्रेमरत्नमणिप्रतिपणस्तनी नाभ्यालबालरोमालीलताफलकुजद्वयी लक्षरोमलताधारता समुन्नेयमध्यमा स्तनभारदलन्मध्य पट्टबन्धवलित्रया अरुणारुणकौसुम्भा वस्त्रभास्वत्कटीतटी रत्नकिङ्किणिकारम्या रशनादामभूषित कामेशज्ञातसौभाग्यमार्दवोरुद्वयान्विता माणिक्यमकुटाकारजानुद्वयविराजिता इन्द्रगोपपरिक्षिप्तस्मरतूणाभजङ्गिका गूढगुल्भ कूर्मपृष्ठ जयिष्णुप्रपदान्विता न कधीधिति सञ्चन्न नमज्जनतमो गुणा पदद्वयप्रभाजालपराकृतसरोरुहा शिञ्जानमणिमञ्जीरमण्डितश्रीपदाम्बुजा मराली मन्दगमना महालावण्यशेवदिः सर्वारुणानवद्याङ्गी सर्वाभरणभूषिता शिवकामेश्वराङ्कस्ता शिवास्वाधीनवल्लभा सुमेरुमध्यशृङ्गस्ता श्रीमन्नगरनायिका चिन्तामणिगृहान्तस्था पञ्चब्रह्मासनस्थिता महापद्माटवी संस्था कदम्बवनवासिनी सुधासागरमध्यस्था कामाक्षी कामदायिनी देवर्षिगणसङ्घातस्तूयमानात्मवैभवा भण्डासुरवधोद्युक्ता शक्तिसेना समन्विता सम्पत्करी समारूढ सिन्धुरौरजसेविता अश्वरूढाधिष्ठिता अश्वकोटिकोटिभिरावृता चक्रराजरथारूढ सर्वायुधपरिष्कृता गेयचक्ररथारूढ मन्त्रिणी परिसेविता किरिचक्ररथारूढदण्डनाथा पुरस्कृता ज्वालामालिनिका क्षिप्तवह्निप्राकारमध्यगा बण्डसैन्यवधोद्युक्ता शक्तिविक्रमहर्षिता नित्यापराक्रमः कोपा निरीक्षणसमत्सुका बण्डपुत्रवधोद्युक्ता बाला विक्रमनन्दिता मन्त्रिण्यम्बा विरचिता विषङ्गवदतोषिता विशुक्रप्राणहरणवाराही वीरनन्दिता कामेश्वरमुखालोककल्पित श्रीगणेश्वर महागणेशनिर्भिन्नविघ्नयन्त्रप्रहर्षिता बण्डासुरेन्द्रनिर्मुक्ता शस्त्रप्रत्यस्त्रवर्षिणी कराङ्गुलिनकोत्पन्ननारायणदशाकृतिः महापाशुपतात्राग्नि निर्दग्धासुरसैनिका कामेश्वरास्त्रनिर्दग्धा सभण्डासुरशून्यका ब्रह्मोपेन्द्रमहेन्द्रादी देवसंस्तुतवैभवा हरनेत्राग्निसन्दग्धा कामसञ्जीवनौषधिः
శ్రీమద్వాగ్భవకూటైక స్వరూపముఖపంకజ కంఠాదకటిపర్యంతా మధ్యకూటస్వరూపిణి శక్తికూటైకతాపన్న కట్యదో భాగధారిణి మూలమంత్రాత్మికా మూలకూటత్రయ కలేవర కులామృతైకరసికా కులసంకేతపాలిని కులాంగనాంకులాంతస్థా కౌలినీ కులయోగిని అకులా సమయాంతస్థా సమయాచార తత్పరా మూలాధారైక నిలయా బ్రహ్మగ్రంథి విభేదిని మణిపూరాంతరుదిత విష్ణుగ్రంథి విభేదిని ఆజ్ఞాచక్రాంతరాలస్థా రుద్రగ్రంథి విభేదిని సహస్రారాంబుజారూఢా సుదాసారాభివర్షిణి తటిల్లతా సమరుచి షట్చక్రోపరి సంస్థిత మహాశక్తి కుండలిని విసతంతు తనీయసి భవానీ భావనాగమ్యా భవారణ్యకుఠారిక భద్రప్రియా భద్రమూర్తి భక్త సౌభాగ్యదాయిని భక్తిప్రియా భక్తిగమ్యా భక్తివర్షా భయాపహ శాంభవీ శారదారాధ్యా శర్వాణి శర్మదాయిని శాంకరీ శ్రీకరీ సాధ్వీ శరచ్చంద్ర నివారణ శాతోదరీ శాంతిమతి నిరాధారా నిరంజన నిర్లేపా నిర్మలా నిత్యా నిరాకారా నిరాకుల నిర్గుణా నిష్కళా శాంతా నిష్కామా నిరుపప్లవ నిత్యముక్తా నిర్వికారా నిష్ప్రపంచా నిరాశ్రయ నిత్యశుద్ధా నిత్యబుద్ధా నిరవద్యా నిరంతరా నిష్కారణా నిష్కళంకా నిరుపాధిర్నిరీశ్వర నీరాగారాగమతని నిర్మదా మదనాశిని నిశ్చింతా నిరహంకారా నిర్మోహా మోహనాశిని నిర్మమా మమతాహంత్రీ నిష్పాపాపాపనాశిని నిష్క్రోధా క్రోధశమని నిర్లోభా లోభనాశిని నిస్సంశయా సంశయఘ్ని నిర్భవా భవనాశిని నిర్వికల్పా నిరాబాధా నిర్భేదా భేదనాశిని నిర్నాశా మృత్యుమతని నిష్క్రియా నిష్పరిగ్రహ నిస్తులా నీలచికురా నిరపాయా నిరత్యయ దుర్లభా దుర్గమా దుర్గా దుఃఖహంత్రీ సుఖప్రదా దుష్టదూరా దురాచార శమనీ దోషవర్జిత సర్వజ్ఞా సాంద్రకరుణా సమానాధికవర్జిత సర్వశక్తిమయీ సర్వమంగళా సద్గతిప్రదా సర్వేశ్వరీ సర్వమయీ సర్వమంత్రస్వరూపిణి సర్వయంత్రాత్మికా సర్వతంత్రరూపా మనోన్మని మాహేశ్వరీ మహాదేవి మహాలక్ష్మీర్మణప్రియా మహారూపా మహాపూజ్యా మహాపాతకనాశిని మహామాయా మహాసత్వ మహాశక్తిర్మహారతిః మహాభోగా మహేశ్వర్యా మహావీర్యా మహాబలా మహాబుద్ధిర్మహాసిద్ధిర్మహాయోగేశ్వరేశ్వరీ మహాతంత్రా మహామంత్రా మహాయంత్రా మహాసన మహాయాగక్రమారాధ్య మహాభైరవ పూజిత మహేశ్వరా మహాకల్పా మహాతాండవ సాక్షిణి మహాకామేశ మహిషీ మహాత్రిపుర సుందరీ చతుషష్ట్యుపచారాఢ్యా చతుషష్టి కళామయీ మహాచతుషష్టి కోటి యోగిని గణసేవిత మనోవిద్యా చంద్ర విద్యా చంద్రమండల మధ్యగా చారురూపా చారుహాత చారుచంద్ర కళాధర చరాచర జగన్నాథ చక్రరాజనికేతన పార్వతీ పద్మనయన పద్మరాగ సమప్రభ పంచప్రేతాసనాసీనా పంచబ్రహ్మస్వరూపిణి చిన్మయీ పరమానంద విజ్ఞానఘనరూపిణి ధ్యానధ్యాతృధ్యేయ రూపా ధర్మాధర్మ వివర్జిత విశ్వరూపా జాగరిణి సుబంధీ తైజసాత్మిక సుప్తా ప్రాజ్ఞాత్మికా తుర్యా సర్వావస్థా వివర్జిత సృష్టికర్త్రీ బ్రహ్మరూపా గోత్రీ గోవిందరూపిణి సంహారిణి రుద్రరూపా తిరోధానకరీశ్వరీ సదాశుభానుగ్రహదా పంచకృత్యపరాయణ భానుమండల మధ్యస్థా భైరవీ భగమాలిని పద్మాసనా భగవతి పద్మనాభ సహోదరీ ఉన్మేష నిమిషోత్పన్న విపన్న భువనావలి సహస్రశీర్షవదన సహస్రాక్షి సహస్రపాద్ ఆ బ్రహ్మ కీట జననీ వర్ణాశ్రమ విధాయిని నిజాజ్ఞారూప నిగమ పుణ్య పుణ్య ఫలప్రద స్తుతి సీమంత సింధూరీ కృతపాదాబ్జధూలిక సకలాగమ సందోహ శుక్తి సంపుట మౌక్తిక పురుషార్థ ప్రదా పూర్ణా భోగిని భువనేశ్వరీ అంబికా నాది నిదనా హరిబ్రహ్మేంద్ర సేవిత నారాయణీ నాదరూపా నామరూప వివర్జిత హ్రీంకారీ హ్రీమతి హృద్యా హేయోపాదేయవర్జిత రాజరాజార్చితా రాజ్ఞీ రమ్యా రాజీవలోచన రంజనీ రమణీరస్యా రణత్కింకిణి మేఖలా రమారాకేందువదనా రతిరూపా రతిప్రియా రక్షాకరీ రాక్షసఘ్నీ రామారమణలంపట
काम्या कामकलारूपा कदम्बकुसुमप्रिया कल्याणी जगति कन्दा करुणारससागर कलावती कलालापा कान्ता कादम्बरी प्रिया वरदा वामनयना वारुणी मदविह्वला विश्वाधिका वेदवेद्या विन्ध्याचलनिवासिनी विधात्री वेदजननी विष्णुमाया विलासिनी क्षेत्रस्वरूपा क्षेत्रेशी क्षेत्रक्षेत्रज्ञपालिनी क्षयवृद्धिर्विनिर्मुक्ता क्षेत्रपालसमर्चिता विजया विमला वन्द्या वन्दारुजनवत्सला वाग्वादिनी वामकेशी वह्निमण्डलवासिनी भक्तिमत्कल्पलतिका पशुपाशविमोचनी संवृता शेषपाषण्डा सदाचारप्रवर्तिका तापत्रयाग्निसन्तप्तः समाह्लादनचन्द्रिका तरुणी तापसाराध्या तनुमध्यातमोपः चित्तिस्तत्पदलक्ष्यार्था चिदेकरसरूपिणी स्वात्मानन्दलविभूत ब्रह्मद्यानन्दसन्ततिः परा प्रत्यक्षतीरूपा पश्यन्ती परदेवता मध्यमा वैखरीरूपा भक्तमानसहंसिका कामेश्वरप्राणनाडी कृतज्ञा कामपूजिता शृङ्गाररससम्पूर्णा जया जालन्धरस्थिता ओड्याणपीठनिलया बिन्दुमण्डलवासिनी रहोयागक्रमाराध्य रहस्तर्पणतर्पिता सद्यप्रसादिनी विश्वसाक्षिणी साक्षिवर्जिता षडङ्गदेवतायुक्ता षड्गुण्यपरिपूरिता नित्यक्लिन्ना निरुपमा निर्वाणसुखदायिनी नित्यषोडशिकारूपा श्रीकण्ठार्धशरीरिणी प्रभावती प्रभारूपा प्रसिद्धा परमेश्वरी मूलप्रकृतिरव्यक्ता व्यक्ता व्यक्तस्वरूपिणी व्यापिनी विविधाकारा विद्या विद्यास्वरूपिणी महाकामेशनयन कुमुदाह्लादकौमुदी भक्ताहार्दतमो भेदभानुमद्भानुसन्ततिः शिवदूती शिवाराध्या शिवमूर्ति शिवङ्करी शिवप्रिया शिवपराशिष्टेष्टा शिष्टपूजिता अप्रमेया सुप्रकाशा मनोवाचामगोचरा चिच्चक्तिश्चेतनारूपा जडश्चक्तिर्जडात्मिका गायत्री व्याहृतिः सन्ध्या द्विजवृन्दनिषेविता तत्त्वासना तत्त्वमयी पञ्चकोशान्तरस्थिता निःसीममहिमा नित्ययौवना मदशालिनी मदघूर्णितरक्ताक्षी मदपाटलगण्डभूः चन्दनद्रवदिग्धाङ्गी चाम्पेयकुसुमप्रिया कुशला कोमलाकारा कुरुकुल्ला कुलेश्वरी कुलकुण्डालया कौलमार्गतत्परसेविता कुमारगणनाथाम्बा तुष्टिपुष्टिर्मतिर्धृतिः शान्तिस्वस्तिमतिः कान्तिर्नन्दिनी विघ्ननाशिनी तेजोवती त्रिनयना लोलाक्षी कामरूपिणी मालिनी हंसिनी माता मलयातलवासिनी सुमुखी नलिनी सुब्रूः शोभनासुरनायिका कालकण्ठी कान्तिमती क्षोभिनी सूक्ष्मरूपिणी वज्रेश्वरी वामदेवी वयोवस्था विवर्जिता सिद्धेश्वरी सिद्धविद्या सिद्धमाता यशस्विनी विशुद्धिचक्रनिलया रक्तवर्णातिलोचना कट्वाङ्गादिप्रहरणा वदनैकसमन्विता पायसान्नप्रिया त्वक्ता पशुलोकभयङ्करी अमृतादिमहाशक्ति संवृता डाकिनीश्वरी अनाहताब्जनिलया श्यामा भावदनद्वया दष्टोज्ज्वला क्षमालाधिधरा रुधिरहंसिता कालरात्र्यादिशक्त्यौघावृता स्निग्धौधनप्रिया महावीरेन्द्रवरदा राकिण्यम्बास्वरूपिणी मणिपूराब्जनिलया वदनत्रयसंयुता वज्रादिकायुधोपेता डामर्याधिविरावृता रक्तवर्णा मांसनिष्ठा गुणान्नप्रीतमानसा समस्तभक्तसुगधा लाकिन्यम्बास्वरूपिणी स्वाधिष्ठानाम् जगता चतुर्वक्त्रमनोहरा शूलाद्यायुधसम्पन्ना पीतवर्णातिगर्विता मेधोनिष्ठा मधुप्रीता बन्दिन्यादिसमन्विता दध्यन्नासक्तहृदया काकिनी रूपधारिणी मूलाधाराम्बुजारूढा पञ्चवक्त्रास्ति संस्थिता अङ्कुशादिप्रहरणा वरदादिनिषेविता मुद्गौदनासक्तचित्ता साकिन्यम्बास्वरूपिणी आज्ञाचक्राब्जनिलया शुक्लवर्णा षडानना मज्जासंस्था हंसवती मुख्यशक्तिसमन्विता हरिद्रानैकरसिका ढाकिनी रूपधारिणी सहस्रदलपद्मस्था सर्ववर्णोपशोभिता सर्वायुधधरा शुक्लसंस्थिता सर्वतोमुखी सर्वौदना प्रीतचित्ता याकिन्यम्बास्वरूपिणी स्वाहा स्वधामतिर्मेधा श्रुतिस्मृतिरनुत्तमा पुण्यकीर्तिः पुण्यलभ्या पुण्यश्रवणकीर्तना
पुलोमजाचिता बन्धमोचनी बन्धुरालका विमर्शरूपिणी विद्या वियदाति जगत्प्रसूः सर्वव्याधिप्रशमनी सर्वमृत्युनिवारिणी अग्रगण्यातिन्त्यरूपा कलिकल्मषनाशिनी कात्यायिनी कालहन्त्री कमलाक्षनिषेविता ताम्बूलपूरितमुखी दाडिनी कुसुमप्रभा मृगाक्षी मोहिनी मुख्या मृडानी मित्ररूपिणी नित्यतृप्ता भक्तनिधि नियन्त्री निखिलेश्वरी मैत्र्यादिवासनालभ्या महाप्रलयसाक्षिणी पराशक्तिः परानिष्ठा प्रज्ञानघनरूपिणी माध्वीपानालसामत्ता मातृकावर्णरूपिणी महाकैलासनिलया मृणालमृदुदुर्लता महनीया दयामूर्तिः महासाम्राज्यशालिनी आत्मविद्या महाविद्या श्रीविद्या कामसेविता श्रीषोडशाक्षरी विद्या त्रिकूटा कामकोटिका कटाक्षकिङ्करी भूतकमला कोटिसेविता शिरस्थिता चन्द्रनिभा फालस्तेन्द्रधनुप्रभा हृदयस्त्रारविप्रख्या त्रिकोणान्तरदीपिका दाक्षायिनी दैत्यहन्त्री दक्षयज्ञविनाशिनी दरान्दोलितदीर्घाक्षी दरहासोज्ज्वलोन्मुखी गुरुमूर्तिर्गुणनिधिः गोमाता कुहजन्मभूः देवेशी दण्डनीतिस्तादहराकाशरूपिणी प्रतिपन्मुख्यरा कान्ता तिथिमण्डलपूजिता कलात्मिका कलानाथा काव्यलापविनोदिनी सचामररमावाणी सव्यदक्षिणसेविता आदिशक्तिरमेयात्मा परमा पावनाकृतिः अनेककोटिब्रह्माण्डजननी दिव्यविग्रह क्लीङ्कारी केवला गुह्य कैवल्यपददायिनी त्रिपुरा त्रिगद्वन्द्या त्रिमूर्तिस्त्रिदशेश्वरी त्र्यक्षरी दिव्यगन्धाढ्या सिन्धूरतिलकाञ्चिता उमाशैलेन्द्रतनया गौरी गन्धर्वसेविता विश्वगर्भा स्वर्णगर्भा वरदा वागदीश्वरी ध्यानगम्या परिच्छेद्या ज्ञानदा ज्ञानविग्रह सर्ववेदान्तसंवेद्या सत्यानन्दस्वरूपिणी लोपामुद्रार्चिता लीला क्लुप्तब्रह्माण्डमण्डल अदृश्यादृश्यरहिता विज्ञात्री वेद्यवर्जिता योगिनी योगदा योग्या योगानन्दा युगन्धरा इच्छाशक्ति क्रियाशक्ति स्वरूपिणी सर्वाधारा सुप्रतिष्ठा सदसुद्रूपधारिणी अष्टमूर्तिरजा जैत्रिलोकयात्रा विधायिनी एकाकिनी भूमरूपा निर्द्वैताद्वैतवर्जिता अन्नदा वसुधा वृद्धा ब्रह्मात्मैक्यस्वरूपिणी बृहती ब्राह्मिणी ब्राह्मी ब्रह्मानन्दा बलिप्रिया भाषारूपा बृहत्सेना भावा भावविभज्जिता सुखाराध्या शुभकरी शोभना सुलभा गतिः राजराजेश्वरी राज्यदायिनी राज्यवल्लभा राजत्कृपा राजपीठनिवेशितनिजाश्रिता राजलक्ष्मीः कोशनाथा चतुरङ्गबलेश्वरी साम्राज्यदायिनी सत्यसन्धा सागरमेखला दीक्षिता दैत्यशमनी सर्वलोकवशङ्करी सर्वार्थदात्री सावित्री सच्चिदानन्दरूपिणी देशकाला परिच्छिन्ना सर्वगा सर्वमोहिनी सरस्वती शास्त्रमयी गुहाम्बा गुह्यरूपिणी सर्वोपाधिविनिर्मुक्ता सदाशिवपतिव्रता सम्प्रदायेश्वरी साध्वी गुरुमण्डलरूपिणी कुलोत्तीर्णा भगाराध्या माया मधुमतीमही गणाम्बा गुह्यकाराध्या कोमलाङ्गी गुरुप्रिया स्वतन्त्रा सर्वतन्त्रेशी दक्षिणामूर्तिरूपिणी सनकादिसमाराध्या शुभज्ञानप्रदायिनी चित्कलानन्दकलिका प्रेमरूपा प्रियङ्करी नामपारायणप्रीता नन्दिविद्यानटेश्वरी मिथ्या जगदधिष्ठाना मुक्तिदा मुक्तिरूपिणी लास्यप्रियालयकरी लज्जारम्भादिवन्दिता भवदा वसुधा वृष्टिः पापारण्यदवानल दौर्भाग्यतूलवातूल जराध्वान्तरविप्रभा भाग्याब्दिचन्द्रिका भक्तचित्तकेकि घना घना रोगपर्वतदम्भूली मृत्युदारि कुठारिका महेश्वरी महाकाली महाग्रासा महाशना अपर्णा चण्डिका चण्डमुण्डासुरनिशोदनी क्षराक्षरात्मिका सर्वलोकेशी विश्वधारिणी त्रिवर्गदात्री सुभगा त्र्यम्बका त्रिगुणात्मिका स्वर्गापवर्गदा शुद्धा जपा पुष्पनिभाकृतिः ओजोवते द्युतिधरा प्रज्ञरूपा प्रियव्रता दुराराध्या दुरादर्शा पाटली कुसुमप्रिया महती मेरुनिलया मन्दारकुसुमप्रिया वीराराध्या विराड्रूपा विरजा विश्वतोमुखी प्रत्यग्रूपा पराकाशा प्राणदा प्राणरूपिणी मार्ताण्डभैरवाराध्या मन्त्रिण्यन्यस्तराज्यधूः
त्रिपुरेशी जयत्सेना निस्त्रैगुण्या परापरा सत्यज्ञानानन्दरूपा सामरस्य परायणा कपर्दिनी कलामाला कामदुःखामरूपिणी कलानिधि काव्यकला रसज्ञा रससेवधिः पुष्टा पुरातना पूज्या पुष्करा पुष्करेक्षणा परञ्ज्योति परन्धामा परमाणो परात्परा पाशहस्ता पाशहन्त्री परमन्त्रविभेदिनी मूर्ता मूर्ता नित्यतृप्ता मुनिमानसहंसिका सत्यव्रता सत्यरूपा सर्वन्तर्यामिनी सती ब्रह्माणी ब्रह्मजननी बहुरूपा बुधार्चिता प्रसवित्री प्रचण्डाज्ञा प्रतिष्ठा प्रकटाकृतिः प्राणेश्वरी प्राणधात्री पञ्चाशत्पीठरूपिणी विशृङ्खला विविक्तस्था वीरमाता भियत्प्रसूः मुकुन्दा मुक्तिनिलया मूलविग्रहरूपिणी भावज्ञा भवरोगग्नि भवचक्रप्रवर्तिनी छन्दस्सारा शास्त्रसारा मन्त्रसारा तलोदरी उदारकीर्तिरुद्धामा वैभवावरणरूपिणी जन्ममृत्युजरा तप्तजनविश्रान्तिदायिनी सर्वोपनिषदुद्घुष्टा शान्त्यतीताकलात्मिका गम्भीरा गगनान्तस्था गर्विता गानलोलुपा कल्पनारहिता काष्ठा कान्ता कान्तार्थविग्रहा कार्यकारणनिर्मुक्ता कामकेलितरङ्गिता कनत्कनकताटङ्का लीला विग्रहधारिणी अजाक्षयविर्मुक्ता मुग्धा क्षिप्रप्रसादिनी अन्तर्मुखसमाराध्या बहिर्मुखसुदुर्लभा त्रयी त्रिवर्गनिलया त्रिस्ता त्रिपुरमालिनी निरामाया निरालम्बा स्वात्मा रामसुधास्कृतिः संसारपङ्कनिर्मग्ना समुद्धरणपण्डिता यज्ञप्रिया यज्ञकर्त्री यजमानस्वरूपिणी धर्माधाराधनाध्यक्षा धनधान्यविवर्धिनी विप्रप्रिया विप्ररूपा विश्वभ्रमणकारिणी विश्वग्रासा विद्रुमाभा वैष्णवी विष्णुरूपिणी अयोनिर्योनिनिलया कूटस्थाकुलरूपिणी वीरगोष्ठी प्रिया वीरा नैष्कर्म्यानादरूपिणी विज्ञानकलना कल्या विदग्धा भैन्दवासिनी तत्त्वाधिका तत्त्वमयी तत्त्वमर्थस्वरूपिणी सामगानप्रिया सौम्या सदाशिवकुटुम्बिनी सव्यापसव्यमार्गस्था सर्वापत्विनिवारिणी स्वस्था स्वभावमधुरा धीरा धीरदमर्चिता चैतन्यार्घ्यसमाराध्य चैतन्यकुसुमप्रिया सदोदिता सदा तुष्टा करुणादित्यपाटला दक्षिणा दक्षिणाराध्यादरस्मेरमुखाम्बुजा कौलिनी केवलानर्घ्या कैवल्यपददायिनी स्तोत्रप्रिया स्तुतिमती श्रुतिसंस्तुतवैभवा मनस्विनी मानवती महेशी मङ्गलाकृतिः विश्वमाता जगद्धात्री विशालाक्षी विराजिनी प्रगल्भा परमोदारा परमोदा मनोमयी व्योमकेशी विमानस्था वज्रिणी वामकेश्वरी पञ्चयज्ञप्रिया पञ्चप्रेतमञ्चादिशायिनी पञ्चमी पञ्चभूतेशी पञ्चसङ्ख्योपचारिणी शाश्वती शाश्वतैश्वर्या शर्मदा शम्भुमोहिनी धरा धरसुता धन्या धर्मिणी धर्मवर्धिनी लोकातीता गुणातीता सर्वातीता शमात्मिका बन्दूककुसुमप्रख्या बालालीना विनोदिनी सुमङ्गले सुखकरी सुवेशाढ्या सुवासिनी सुवासिन्यर्चनप्रीता शोभना शुद्धमानसा बिन्दुतर्पणसन्तुष्टा पूर्वजा त्रिपुराम्बिका दशमुद्रा समाराध्या त्रिपुरा श्रीवशङ्करी ज्ञानमुद्रा ज्ञानगम्या ज्ञानज्ञेयस्वरूपिणी योनिमुद्रा त्रिकण्डेशी त्रिगुणाम्बा त्रिकोणगा अनघाद्भुतचारित्रा वाञ्छितार्थप्रदायिनी अभ्यासातिशयज्ञाता षडध्वातीतरूपिणी अव्याजकरुणामूर्तिरज्ञानध्वान्तदीपिका आभालगोपविदिता सर्वानुल्लङ्घ्य शासना श्रीचक्रराजनिलया श्रीमत्त्रिपुरसुन्दरी श्रीशिवाशुवशक्तैक्यरूपिणी ललिताम्बिका एवं श्रीललिता देव्याः नाम्नां साहस्रकं जगुः हरिः ओम् जातवेदते सुरवामसो ममराति यतो निदहाति वेदः सनः पर्षदति दुर्गाणि विश्वानावेव सिन्धुम् दुरितात्यग्निः तामग्निवर्णा
ज्वलन्तीम् वैरोचनीम् कर्मफलेषु जुष्टाम् दुर्गाम् देवीगुम् शरणमहम् प्रपद्ये सुतरसि तरसे नमः अग्ने त्वम् पारयानव्यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा ओश्च पृथ्वी बहुला न उर्वे भवातोकायतनयाय शय्योः विश्वानि नो दुर्गः जातवेदस्सिन्धुन्ननावादुरितातिपर्षि अग्ने अत्रिवन्मनसा गृणालोऽस्माकम् बोध्यविदातनूनाम् ऋतनाजितगम् सहमानमुग्रमग्निगम् हुवेम परमात्तरस्तात् तनः पर्षदति दुर्गाणि विश्वाक्षामद्देवो अतिदुरितात्यग्निः रत्नोषिकमेड्यो अध्वरेषु सनाज्यहोतानौ यच्च दत्ति स्वाञ्जाग्ने तनुवम् पिप्रयस्वास्मभ्यम् च सौभगमायजस्व गोभिर्जुष्टमयुजो निषिक्तम् तवेन्द्रविष्णोरनुसञ्चरेम नाकस्य पृष्ठमभिसंवसानो वैष्णवीम् लोकैकमादयन्ताम् ॐ कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात् रत्नैकल्पितमासनम् हिमजलैः स्नानम् च दिव्याम्बरम् नानारत्नविभूषितम् मृगमदा मोदाङ्कितम् चन्दनम् जातीचम्पकबिल्वपत्ररचितम् पुष्पम् च धूपम् तथा दीपम् देवदयानिधे पशुपते हृत्कल्पितम् गृह्यता सौवर्णे नवरत्नखण्डरचिते पात्रे घृतम् पायसम् भक्ष्यम् पञ्चविधम् पयोदधियुतम् रम्भाफलम् पानकम् शाखानामयुतम् जलम् रुचिकरम् कर्पूरखण्डोज्ज्वलम् ताम्बूलम् मनसा मया विरचितम् भक्त्या प्रभो स्वीकुरु छत्रम् चामरयोर्युगम् व्यजनकम् च आदर्शकम् निर्मलम् वीणाभेरिमृदङ्गकाहलकला गीतम् च नृत्यम् तथा साष्टाङ्गम् प्रणतिस्तुतिर्बहुविधाः ह्येतत्समस्तम् मया सङ्कल्पेन समर्पितम् तव विभो पूजाम् गृहाण प्रभो आत्मा त्वम् गिरिजामतिः सहचराः प्राणशरीरम् गृहम् पूजादे विषयोपभोगरचना निद्रा समाधिस्थितिः सञ्चारः पदयो प्रदक्षिणविधिः स्तोत्राणि सर्वा गिरो यद्यत्कर्म करोमि तत्तदखिलम् शम्भो तवाराधनम् करचरणकृतं वा कायजं कर्मजं वा
श्रवणनयनजं वा मानसं वापराधम् विहितमवि